प्रियमित्राणि नमस्कारः। दशमकक्ष्यायाः मणिकासंस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्थपाठस्य तृतीयं भागं पठामः। पाठस्य नाम अस्ति नास्ति त्यागसमं सुखम्। प्रथमभागे द्वितीये भागे च बोधिसत्त्वस्य दानशीलतां दृष्ट्वा तस्य परीक्षणं कर्तुम् इन्द्रः विप्ररूपेण आगतवान्। तदा सः विप्रः तस्मै बोधिसत्त्वाय नेत्रदानं करोतु इति पृच्छति। तदा बोधिसत्त्वः किं करोति इति अस्मिन् भागे पश्यामः। अधुना तृतीयभागस्य प्रथमं वाक्यं पश्यामः। नाहं स्वर्गं न मोक्षं वा कामये, किन्तु आर्तानां परित्राणाय एव मे निश्चयः। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् राजा बोधिसत्त्वः। स्वर्गम् इत्यत्र स्वर्ग इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् वैकुण्ठम् अथवा देवलोकम्। न इति अव्ययपदं मा इत्यर्थं बोधयति। मोक्षम् इत्यत्र मोक्ष इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् मुक्तिं। वा इति अव्ययपदम् अथवा इत्यर्थं बोधयति। कामये इत्यत्र आत्मनेपदीयकमुधातुः लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् इच्छामि। किन्तु इति अव्ययपदं वर्तते, अर्थात् अपितु। आर्तानाम् इत्यत्र आर्ता इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनम् अस्ति, अर्थात् पीडितानां। परित्राणाय इत्यत्र परित्राण इति अकारान्तनपुंसकलिङ्गशब्दस्य चतुर्थी विभक्तेः एकवचनम् अस्ति, अर्थात् रक्षणाय। एव इति अव्ययपदं केवलम् इत्यर्थं बोधयति। मे इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् मम अथवा बोधिसत्त्वस्य। निश्चयः इत्यत्र निश्चय इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् सङ्कल्पः अथवा प्रतिज्ञा। मित्राणि, अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन अवगच्छामः। अत्र अहम् इति पदेन कस्य परामर्शः अस्ति? अत्र अहम् इति पदेन राज्ञः बोधिसत्त्वस्य परामर्शः अस्ति। राजा बोधिसत्त्वः किं न इच्छति? राजा बोधिसत्त्वः स्वर्गं मोक्षं वा न इच्छति। राज्ञः बोधिसत्त्वस्य निश्चयः कः अस्ति? आर्तानां परित्राणम् एव राज्ञः बोधिसत्त्वस्य निश्चयः अस्ति। आर्तानाम् इति पदस्य अर्थः कः अस्ति? आर्तानाम् इति पदस्य अर्थः दुःखितानां, पीडितानाम् इति अस्ति। परित्राणम् इति पदस्य अर्थः कः अस्ति? परित्राणम् इति पदस्य अर्थः रक्षणम् इति अस्ति। राजा किं न इच्छति? एवं किम् इच्छति? राजा स्वर्गं मोक्षं वा न इच्छति, अपितु पीडितजनानां रक्षां कर्तुम् इच्छति। अधुना अग्रिमं वाक्यं पश्यामः। अस्य याच्या वृथा मा अस्तु। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अस्य इत्यत्र इदम् इति मकारान्तसर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् एतस्य विप्रस्य। याच्या
इत्यत्र याच्या इति आकारान्तस्त्रीलिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् याचनम् अथवा याचना। वृथा इत्यत्र वृथा इति अव्ययपदं वर्तते, अर्थात् व्यर्थम्। मा इति अव्ययपदं वर्तते, अर्थात् न। अस्तु इत्यत्र अस् धातुः लोट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् भवतु। मित्राणि, अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन अवगच्छामः। अस्य इति पदं कस्य कृते प्रयुक्तम् अस्ति? अस्य इति पदं विप्रस्य कृते प्रयुक्तम् अस्ति। विप्रस्य का वृथा मा भवतु? विप्रस्य याच्या वृथा मा भवतु। याच्या इति पदस्य अर्थः कः भवति? याच्या इति पदस्य अर्थः याचना इति भवति। कस्य याचना व्यर्था न भवतु इति राजा वदति? विप्रस्य अर्थात् याचकस्य याचना व्यर्था मा भवतु इति राजा वदति। अधुना अग्रिमं वाक्यं पश्यामः। इत्युक्त्वा स राजा वैद्योक्तविधिना नीलोत्पलम् इव एकं चक्षुः शनैः अक्षतम् उत्पाट्य प्रीत्या याचकाय समर्पितवान्। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। इत्युक्त्वा इति अव्ययपदम् अस्ति। अत्र इति उक्त्वा इति सन्धिविच्छेदः वर्तते, अर्थात् एवम् उक्त्वा। सः इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् असौ बोधिसत्त्वः। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनं वर्तते, अर्थात् नृपः बोधिसत्त्वः। वैद्योक्तविधिना इत्यत्र वैद्योक्तविधि इति इकारान्तपुल्लिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् वैद्योक्तरीत्या। वैद्येन उक्तम् इति वैद्योक्तम्, तेन वैद्योक्तेन, वैद्योक्तेन विधिना वैद्योक्तविधिना इति विग्रहः। नीलोत्पलम् इत्यत्र नीलोत्पल इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् पङ्कजम्। इव इति अव्ययपदं वर्तते, अर्थात् सदृशम्। एकम् इत्यत्र एका इति नित्य एकवचनसङ्ख्यावाचकशब्दस्य द्वितीया विभक्तेः रूपं वर्तते, अर्थात् एकसङ्ख्या। चक्षुः इत्यत्र चक्षुष् इति षकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् नेत्रम्। शनैः इति अव्ययपदं वर्तते, अर्थात् मन्दम्। अक्षतम् न क्षतम् अक्षतम्। अत्र क्षणधातुः क्तप्रत्ययः अकारान्तनपुंसकलिङ्गविशेषणशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् क्षतिग्रस्तं विना। उत्पाट्य इत्यत्र उद् उपसर्गः निजन्तपट् धातुः ल्यप्रत्ययः वर्तते, अर्थात् मूलोच्छेदनं कृत्वा। प्रीत्या इत्यत्र इकारान्तस्त्रीलिङ्गप्रीतिशब्दः तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् प्रेम्णा अथवा आनन्दपूर्वकम्। याचकाय इत्यत्र अकारान्तपुल्लिङ्गयाचकशब्दस्य चतुर्थी विभक्तेः एकवचनम् अस्ति, अर्थात् विप्राय। समर्पितवान् इत्यत्र सम् उपसर्गः ऋ धातुः क्तवतु प्रत्ययः अस्ति। अत्र तकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति,
अर्थात् समर्पणं कृतवान्। मित्राणि, अस्मिन् वाक्ये नीलोत्पलम्, अक्षतम्, एकम् एतत्त्रयं विशेषणपदम् एवं चक्षुः विशेष्यपदम् अस्ति। अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन पश्यामः। समर्पितवान् अर्थात् दत्तवान्। कः समर्पितवान्? सः राजा समर्पितवान्। सः राजा कस्मै समर्पितवान्? सः राजा याचकाय समर्पितवान्। सः राजा किं याचकाय समर्पितवान्? सः राजा एकं चक्षुः याचकाय समर्पितवान्। सः राजा एकं कीदृशं चक्षुः याचकाय समर्पितवान्? सः राजा एकम् अक्षतं चक्षुः याचकाय समर्पितवान्। सः राजा कथमिव एकम् अक्षतं चक्षुः याचकाय समर्पितवान्? सः राजा नीलोत्पलम् इव एकम् अक्षतं चक्षुः याचकाय समर्पितवान्। सः राजा नीलोत्पलम् इव एकम् अक्षतं चक्षुः किं कृत्वा याचकाय समर्पितवान्? सः राजा नीलोत्पलम् इव एकम् अक्षतं चक्षुः शनैः उत्पाट्य याचकाय समर्पितवान्। सः राजा केन विधिना नीलोत्पलम् इव एकम् अक्षतं चक्षुः शनैः उत्पाट्य याचकाय समर्पितवान्? सः राजा वैद्योक्तविधिना नीलोत्पलम् इव एकम् अक्षतं चक्षुः शनैः उत्पाट्य याचकाय समर्पितवान्। किं कृत्वा सः राजा वैद्योक्तविधिना नीलोत्पलम् इव एकम् अक्षतं चक्षुः शनैः उत्पाट्य याचकाय समर्पितवान्? इत्युक्त्वा स राजा वैद्योक्तविधिना नीलोत्पलम् इव एकम् अक्षतं चक्षुः शनैः उत्पाट्य याचकाय समर्पितवान्। अधुना अग्रिमं वाक्यं पश्यामः। सः अपि तत् नेत्रं यथास्थानम् अस्थापयत्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। सः इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विप्रः। अपि इति अव्ययपदं वर्तते, अर्थात् भी इति हिन्द्याम्। तत् इत्यत्र तद् इति दकारान्तनपुंसकलिङ्गसर्वनामशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् नेत्रम्। नेत्रम् इत्यत्र नेत्र इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् चक्षुः। यथास्थानम् इति अव्ययपदम् अस्ति, अर्थात् उचिते स्थाने। अस्थापयत् इत्यत्र स्थाधातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् स्थापितवान्। मित्राणि, अधुना भावावबोधनं कुर्मः। अस्थापयत् अर्थात् स्थापितवान्। कः अस्थापयत्? सः विप्रः अस्थापयत्। सः विप्रः किम् अस्थापयत्? सः विप्रः नेत्रम् अस्थापयत्। सः विप्रः किं नेत्रम् अस्थापयत्? सः विप्रः तत् नेत्रम् अस्थापयत्। सः विप्रः तत् नेत्रं कुत्र अस्थापयत्? सः विप्रः तत् नेत्रं यथास्थानम् अस्थापयत्। अधुना अग्रिमं वाक्यं पश्यामः। ततो महीपालः द्वितीयं नेत्रमपि शनैः निष्कास्य तस्मै ददौ। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। ततः इति अव्ययपदम् अस्ति, अर्थात् अनन्तरं। महीपालः इत्यत्र महीपाल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् भूरक्षकः अथवा राजा बोधिसत्त्वः। द्वितीयम् इत्यत्र
द्वितीय इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अन्यत्। नेत्रम् इत्यत्र नेत्र इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् चक्षुः। अपि इति अव्ययपदम् अस्ति, अर्थात् भी इति हिन्द्याम्। शनैः इति अव्ययपदं मन्दम् इत्यर्थं बोधयति। निष्कास्य इत्यत्र निस् उपसर्गः कास् धातुः ल्यप्रत्ययः वर्तते, अर्थात् निष्कासनं कृत्वा। तस्मै इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य चतुर्थी विभक्तेः एकवचनं वर्तते, अर्थात् विप्राय। ददौ इत्यत्र दाधातुः लिट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् दत्तवान्। मित्राणि, अधुना अस्य भावावबोधनं कुर्मः। ददौ अर्थात् दत्तवान्। कः ददौ? महीपालः ददौ। महीपालः किं ददौ? महीपालः नेत्रं ददौ। महीपालः किं नेत्रं ददौ? महीपालः द्वितीयम् अपि नेत्रं ददौ। महीपालः द्वितीयम् अपि नेत्रं कस्मै ददौ? महीपालः द्वितीयम् अपि नेत्रं तस्मै, अर्थात् विप्राय ददौ। महीपालः द्वितीयम् अपि नेत्रं किं कृत्वा तस्मै विप्राय ददौ? महीपालः द्वितीयम् अपि नेत्रं शनैः निष्कास्य तस्मै विप्राय ददौ। कदा महीपालः द्वितीयम् अपि नेत्रं शनैः निष्कास्य तस्मै विप्राय ददौ? तदनन्तरं महीपालः द्वितीयम् अपि नेत्रं शनैः निष्कास्य तस्मै विप्राय ददौ। अधुना अग्रिमं वाक्यं पश्यामः। अथ विस्मितः शक्रः अचिन्तयत्। अहो धृतिः, अहो सत्वम्, अहो सत्त्वहितैषिता। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अथ इति अव्ययपदम् अस्ति, अर्थात् अनन्तरं। विस्मितः अर्थात् आश्चर्यचकितः। शक्रः इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् देवराजः। अचिन्तयत् इत्यत्र चिन्त् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् चिन्तितवान्। अहो इति आश्चर्यसूचकम् अव्ययपदं वर्तते, अर्थात् आश्चर्यम्। धृतिः इत्यत्र धृति इति इकारान्तस्त्रीलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् एतावत् धैर्यम् अथवा एतावती दृढता। सत्वम् इत्यत्र सत्व इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् एतावान् सत्त्वगुणः अथवा एतावान् उत्तमस्वभावः। सत्त्वहितैषिता इत्यत्र सत्त्वहितैषिता इति आकारान्तस्त्रीलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् सत्त्वपक्षधरा। मित्राणि, अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन जानीमः। अचिन्तयत् अर्थात् चिन्तितवान्। कः अचिन्तयत्? शक्रः अचिन्तयत्। कीदृशः शक्रः अचिन्तयत्? विस्मितः शक्रः अचिन्तयत्। विस्मितः शक्रः किम् अचिन्तयत्? विस्मितः शक्रः अहो धृतिः, अहो सत्वम्, अहो सत्त्वहितैषिता इति अचिन्तयत्। अधुना अग्रिमं वाक्यं पश्यामः। नायं चिरं परिक्लेशम् अनुभवितुम् अर्हति। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। नायं न
अयम् इति विच्छेदः। न इत्यत्र निषेधार्थकम् अव्ययपदं वर्तते, अर्थात् मा। अयम् इत्यत्र पुल्लिङ्गसर्वनाम इदं शब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् एषः। चिरम् इति अव्ययपदं वर्तते, बहुकालं यावत् इत्यर्थः। परिक्लेशम् इत्यत्र परि उपसर्गपूर्वकं क्लेश इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् कष्टम् अथवा पीडा। अनुभवितुम् इत्यत्र अनु उपसर्गः भूधातुः तुमुन् प्रत्ययः अव्ययपदं च वर्तते, अर्थात् सोढुम्। अर्हति इत्यत्र अर्हधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् शक्नोति। अधुना अस्य भावावबोधनं कुर्मः। न अर्हति अर्थात् न शक्नोति। कः न अर्हति? अयम्, अर्थात् बोधिसत्त्वः न अर्हति। अयं बोधिसत्त्वः किं कर्तुं न अर्हति? अयं बोधिसत्त्वः अनुभवितुं न अर्हति। अयं बोधिसत्त्वः किम् अनुभवितुं न अर्हति? अयं बोधिसत्त्वः परिक्लेशम् अनुभवितुं न अर्हति। अयं बोधिसत्त्वः कीदृशं परिक्लेशम् अनुभवितुं न अर्हति? अयं बोधिसत्त्वः चिरं परिक्लेशम् अनुभवितुं न अर्हति। नायं चिरं परिक्लेशम् अनुभवितुम् अर्हति इति कः वदति? नायं चिरं परिक्लेशम् अनुभवितुम् अर्हति इति विप्रः वदति। अधुना अग्रिमं वाक्यं पश्यामः। अतः प्रयतिषि चक्षुषोऽस्य पुनः प्रत्यारोपणाय इति, अर्थात् अतः पुनः अस्य चक्षुषः प्रत्यारोपणाय प्रयतिष्ये इति। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अतः इति अव्ययपदम् अस्ति, अर्थात् एतस्मात् कारणात्। पुनः इति अव्ययपदम् अस्ति, अर्थात् भूयः। अस्य इत्यत्र इदं सर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् एतस्य बोधिसत्त्वस्य। चक्षुः इत्यत्र षकारान्तनपुंसकलिङ्गचक्षुः शब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् नेत्रम्। प्रत्यारोपणाय इत्यत्र प्रत्यारोपण इति अकारान्तनपुंसकलिङ्गशब्दस्य चतुर्थी विभक्तेः एकवचनं वर्तते, अर्थात् पुनः संस्थापनाय। प्रयतिष्ये इत्यत्र प्र उपसर्गः आत्मनेपदीय यत् धातुः लृट्लकारः उत्तमपुरुषः एकवचनं वर्तते, अर्थात् प्रयत्नं करिष्यामि। अधुना भावावबोधनं कुर्मः। प्रयतिष्ये अर्थात् प्रयत्नं करिष्यामि। किमर्थं प्रयतिष्ये? प्रत्यारोपणाय प्रयतिष्ये। प्रत्यारोपणाय इति पदस्य कः अर्थः अस्ति? प्रत्यारोपणाय इति पदस्य अर्थः पुनः स्थापनस्य कृते इति अस्ति। कस्य प्रत्यारोपणाय प्रयतिष्ये? चक्षुषः प्रत्यारोपणाय प्रयतिष्ये। कस्य चक्षुषः प्रत्यारोपणाय प्रयतिष्ये? अस्य अर्थात् राज्ञः चक्षुषः प्रत्यारोपणाय प्रयतिष्ये। कः कथयति पुनः अस्य चक्षुषः प्रत्यारोपणाय प्रयतिष्ये? विप्रः कथयति, अतः पुनः अस्य चक्षुषः प्रत्यारोपणाय प्रयतिष्ये इति। अधुना अग्रिमं वाक्यं पश्यामः। कतिपयैः दिनैः व्रणविरोपणे जाते एकदा राजा सरोवरस्य समीपे विहरति स्म। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। कतिपयैः इत्यत्र
अकारान्तसर्वनामकतिपयशब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति, अर्थात् कैश्चित्। दिनैः इत्यत्र अकारान्तनपुंसकलिङ्गदिनशब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति, अर्थात् दिवसैः। व्रणविरोपणे इत्यत्र व्रणविरोपण इति अकारान्तनपुंसकलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति, अर्थात् व्रणस्य विरोपणे। जाते इत्यत्र जन् धातुः क्त प्रत्ययः अस्ति। अत्र अकारान्तनपुंसकलिङ्गजातशब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति, अर्थात् भूते सति। एकदा इति अव्ययपदम् अस्ति, अर्थात् एकस्मिन् समये। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् बोधिसत्त्वः। सरोवरस्य इत्यत्र सरोवर इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् तडागस्य। समीपे इत्यत्र समीप इति अकारान्तपुल्लिङ्गक्रियाविशेषणशब्दस्य सप्तमी विभक्तेः एकवचनं वर्तते, अर्थात् पार्श्वे। विहरति इत्यत्र वि उपसर्गः हृ धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् विहारं करोति। स्म इति अव्ययपदम् अस्ति, अर्थात् थ इति हिन्द्याम्। मित्राणि, अधुना भावावबोधनं कुर्मः। विहरति स्म अर्थात् विहारं करोति स्म। कः विहरति स्म? राजा विहरति स्म। कदा राजा विहरति स्म? व्रणविरोपणे जाते राजा एकदा विहरति स्म। कियद्भिः दिनैः व्रणविरोपणे जाते एकदा राजा विहरति स्म? कतिपयैः दिनैः व्रणविरोपणे जाते एकदा राजा विहरति स्म। कतिपयैः दिनैः व्रणविरोपणे जाते एकदा राजा कुत्र विहरति स्म? कतिपयैः दिनैः व्रणविरोपणे जाते एकदा राजा सरोवरस्य समीपे विहरति स्म। अग्रिमं वाक्यं पश्यामः। तदा तस्य पुरतः पुनः देवराजः शक्रः उपस्थितः भूत्वा तस्य त्यागवृत्तिं प्रशंसन् अवदत्। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। तदा इति अव्ययपदं वर्तते, तस्मिन् समये इत्यर्थः। तस्य इत्यत्र तद् इति सर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् राज्ञः बोधिसत्त्वस्य। पुरतः इति अव्ययपदम् अस्ति, अर्थात् समक्षम्। पुनः इति अव्ययपदं भूयः इत्यर्थं बोधयति। देवराजः इत्यत्र देवराज इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् देवानां राजा। शक्रः इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् इन्द्रः। उपस्थितः इत्यत्र उपस्थित इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् आगतः। भूत्वा इत्यत्र भूधातुः क्त्वा प्रत्ययः अव्ययपदं वर्तते, अर्थात् होकर् इति हिन्द्याम्। तस्य इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् राज्ञः बोधिसत्त्वस्य। त्यागवृत्तिम् इत्यत्र त्यागवृत्ति इति इकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् उदारताम्। प्रशंसन्
इत्यत्र प्र उपसर्गः शंस् धातुः शत्रुप्रत्ययः पुल्लिङ्गे प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् प्रशंसां कुर्वन्। अवदत् इत्यत्र वद् धातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् उक्तवान्। मित्राणि, अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। अवदत् अर्थात् उक्तवान्। कः अवदत्? शक्रः अवदत्। कः शक्रः अवदत्? देवराजः शक्रः अवदत्। कस्य पुरतः देवराजः शक्रः अवदत्? तस्य अर्थात् राज्ञः बोधिसत्त्वस्य पुरतः देवराजः शक्रः अवदत्। तस्य पुरतः देवराजः शक्रः किं कृत्वा अवदत्? तस्य पुरतः देवराजः शक्रः उपस्थितः भूत्वा अवदत्। तस्य पुरतः देवराजः शक्रः उपस्थितः भूत्वा किं कुर्वन् अवदत्? तस्य पुरतः देवराजः शक्रः उपस्थितः भूत्वा प्रशंसन् अवदत्। तस्य पुरतः देवराजः शक्रः उपस्थितः भूत्वा तस्य किं प्रशंसन् अवदत्? तस्य पुरतः देवराजः शक्रः उपस्थितः भूत्वा तस्य त्यागवृत्तिं प्रशंसन् अवदत्। अधुना अग्रिमं श्लोकं पश्यामः। शक्रोऽहमस्मि देवेन्द्रस्त्वत्समीपमुपागतः वरं वृणीष्व राजर्षे यदिच्छसि तदुच्यताम्। अधुना वयम् अस्य श्लोकस्य पदच्छेदं पश्यामः। शक्रः अहम् अस्मि देवेन्द्रः त्वत् समीपम् उपागतः वरं वृणीष्व राजर्षे यत् इच्छसि तत् उच्यताम्। अधुना वयम् अस्य श्लोकस्य अन्वयं पश्यामः। राजर्षे अहं देवेन्द्रः शक्रः त्वत्समीपम् उपागतः अस्मि वरं वृणीष्व यत् इच्छसि तत् उच्यताम्। अधुना अस्य भावार्थं पश्यामः। हे नृपश्रेष्ठ बोधिसत्त्वा, अहं देवराजः इन्द्रः तव समीपम् आगतः अस्मि। अहं तव उपरि अतिप्रसन्नः अस्मि। त्वम् ईप्सितं वरं याचस्व। कथय किमिच्छसि? त्वं यदपि कथयिष्यसि तद् अहं निश्चयेन दास्यामि। अधुना वयम् अस्य श्लोकस्य आङ्ग्लार्थं पश्यामः। O Rajarishi Bodhisattva, I am Shakra, the king of Devas, arrived at your doorsteps. Please ask and get the boon you desire. अधुना अस्य श्लोकस्य शब्दार्थान् पश्यामः। राजर्षे इत्यत्र राजर्षि इति इकारान्तपुल्लिङ्गशब्दस्य सम्बोधने एकवचनं वर्तते, अर्थात् हे राजन् बोधिसत्त्वा। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् शक्रः। देवेन्द्रः इत्यत्र देवेन्द्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् देवानां राजा। शक्रः इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् इन्द्रः अथवा देवराजः। त्वत् इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् तव। समीपम् इति अव्ययपदं वर्तते, अर्थात् पार्श्वे। उपागतः इत्यत्र उप आङ् उपसर्गौ गम् धातुः क्त प्रत्ययः वर्तते, अर्थात् आगतवान्। वरम् इत्यत्र वर इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात्
वरदानं वृणीष्व इत्यत्र व्रीन् धातुः लोट्लकारः मध्यमपुरुषः एकवचनं वर्तते, अर्थात् चयनं करोतु। यत् इत्यत्र यद् इति दकारान्तसर्वनामनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् यत्किमपि। इच्छसि इत्यत्र इष् धातुः लट्लकारः मध्यमपुरुषः एकवचनम् अस्ति, अर्थात् इच्छां करोषि। तत् इत्यत्र तद् इति दकारान्तनपुंसकलिङ्गसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् वस्तु। उच्यताम् इत्यत्र आत्मनेपदीयवच् धातुः लोट्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् वदतु। मित्राणि, अधुना अस्य श्लोकस्य प्रश्नोत्तराणि पश्यामः। उपागतः अस्मि अर्थात् आगतः अस्मि। कः उपागतः अस्ति? देवेन्द्रः शक्रः उपागतः अस्ति। देवेन्द्रः शक्रः कुत्र उपागतः अस्ति? देवेन्द्रः शक्रः तव समीपम् उपागतः अस्ति। तव इति पदेन कः अभिप्रायः अस्ति? तव इति पदेन राज्ञः बोधिसत्त्वस्य इति अभिप्रायः अस्ति। देवेन्द्रः शक्रः राज्ञः बोधिसत्त्वस्य समीपम् आगत्य किं कथयति? देवेन्द्रः शक्रः राज्ञः बोधिसत्त्वस्य समीपम् आगत्य याचनां कर्तुं कथयति। देवेन्द्रः शक्रः राज्ञः बोधिसत्त्वस्य समीपम् आगत्य कां याचनां कर्तुं कथयति? देवेन्द्रः शक्रः राज्ञः बोधिसत्त्वस्य समीपम् आगत्य यत् वरम् इच्छसि तत् याच्यताम् इति कथयति। अधुना अग्रिमं वाक्यं पश्यामः। एवम् उक्तेन राज्ञा नेत्रार्थं प्रार्थिते सति शक्रस्य प्रभावेण आत्मनः सत्यपुण्यबलेन च तस्य प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्, ततः द्वितीयमपि। अधुना अस्य शब्दार्थान् भावं च अवगच्छामः। एवम् इति अव्ययपदम् अस्ति, अर्थात् अनेन प्रकारेण। उक्तेन इत्यत्र वच् धातुः क्त प्रत्ययः वर्तते। अत्र उक्त इति अकारान्तनपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनरूपं वर्तते, अर्थात् कथितेन। राज्ञा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् महाराजेन। नेत्रार्थम् इति अव्ययपदं नेत्रनिमित्तम् इत्यर्थं बोधयति। प्रार्थिते सति प्रार्थनायां कृतायां सत्याम्, अर्थात् याचिते सति। शक्रस्य इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् इन्द्रस्य। प्रभावेण इत्यत्र प्रभाव इति अकारान्तपुल्लिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् माहात्म्येन। आत्मनः इत्यत्र आत्मन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् स्वस्य। सत्यपुण्यबलेन इत्यत्र सत्यपुण्यबल इति अकारान्तनपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् उत्तमपुण्यफलेन। तस्य इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् राज्ञः बोधिसत्त्वस्य। प्रथमम् इत्यत्र प्रथम इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् आदिमम्। एकम् इति संख्यावाचकनपुंसकलिङ्ग एकशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते,
चक्षुः इत्यत्र चक्षुष् इति षकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् नेत्रम्। प्रतिष्ठितम् इत्यत्र प्र उपसर्गः स्थाधातुः क्त प्रत्ययः नपुंसकलिङ्गम् एकवचनं वर्तते, अर्थात् स्थितम्। अभवत् इत्यत्र भूधातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् जातम्। ततः इति अव्ययपदं वर्तते, अर्थात् अनन्तरम्। द्वितीयम् इत्यत्र द्वितीय इति संख्यावाचकनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् अन्यत् नेत्रम्। मित्राणि, अधुना वयम् अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन जानीमः। अभवत् अर्थात् जातम्। किम् अभवत्? प्रतिष्ठितम् अभवत्। किं प्रतिष्ठितम् अभवत्? प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्। कस्य प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्? तस्य, अर्थात् राज्ञः बोधिसत्त्वस्य प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्। राज्ञः प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्। तदनन्तरं किमभवत्? राज्ञः प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्। तदनन्तरं द्वितीयमपि प्रतिष्ठितम् अभवत्। केन बलेन राज्ञः प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्? ततः द्वितीयमपि प्रतिष्ठितम् अभवत्। आत्मनः सत्यपुण्यबलेन च राज्ञः प्रथमम् एकं चक्षुः प्रतिष्ठितम् अभवत्। ततः द्वितीयमपि प्रतिष्ठितम् अभवत्। कस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्? शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्। किं कृते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्? प्रार्थिते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्। कस्य कृते प्रार्थिते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्? नेत्रस्य कृते प्रार्थिते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्। केन प्रार्थिते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्? राज्ञा प्रार्थिते सति शक्रस्य प्रभावेण राज्ञः चक्षुः प्रतिष्ठितम् अभवत्। अधुना अग्रिमं वाक्यं पश्यामः। भूयः प्रीतः शक्रः वरम् अददात्, शतयोजनपर्यन्तं शैलानां पारञ्च द्रष्टुं समर्थः भव इति। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। भूयः इति अव्ययपदम् अस्ति, अर्थात् बहु। प्रीतः इत्यत्र प्रीत इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् प्रसन्नः। शक्रः इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् इन्द्रः अथवा देवराजः। वरम् इत्यत्र वर इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वरदानम्। अददात् इत्यत्र दाधातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् दत्तवान्। शतयोजनपर्यन्तम् अर्थात् शतयोजनानि यावत्। शैलानाम् इत्यत्र शैल इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनं वर्तते, अर्थात् पर्वतानां। पारम् अर्थात् अनन्तरम् अथवा अग्रे। द्रष्टुम् इत्यत्र दृश् धातुः तुमुन् प्रत्ययः अव्ययपदं वर्तते, अर्थात् दर्शनं कर्तुम्। समर्थः
इत्यत्र समर्थ इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् योग्यः। भव इत्यत्र भूधातुः लोट्लकारः मध्यमपुरुषः एकवचनम् अस्ति, अर्थात् भवतु। मित्राणि, अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। अददात् अर्थात् दत्तवान्। कः अददात्? शक्रः अददात्। शक्रः किम् अददात्? शक्रः वरम् अददात्। कीदृशः शक्रः वरम् अददात्? प्रीतः शक्रः वरम् अददात्। प्रीतः शक्रः किं वरम् अददात्? प्रीतः शक्रः समर्थः भव इति वरम् अददात्। प्रीतः शक्रः किं कर्तुं समर्थः भव इति वरम् अददात्? प्रीतः शक्रः द्रष्टुं समर्थः भव इति वरम् अददात्। प्रीतः शक्रः किं द्रष्टुं समर्थः भव इति वरम् अददात्? प्रीतः शक्रः पारं द्रष्टुं समर्थः भव इति वरम् अददात्। प्रीतः शक्रः केषां पारं द्रष्टुं समर्थः भव इति वरम् अददात्? प्रीतः शक्रः शैलानां पारं द्रष्टुं समर्थः भव इति वरम् अददात्। प्रीतः शक्रः कियत्पर्यन्तं शैलानां पारं द्रष्टुं समर्थः भव इति वरम् अददात्? प्रीतः शक्रः शतयोजनपर्यन्तं शैलानां पारं च द्रष्टुं समर्थः भव इति वरम् अददात्। अधुना वयम् अग्रिमं वाक्यं पश्यामः। इति उक्त्वा शक्रः तत्रैव अन्तर्हितः अभवत्। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। इति अव्ययपदं वर्तते, अर्थात् एवम्। उक्त्वा इत्यत्र वच् धातुः क्त्वा प्रत्ययः अव्ययपदं वर्तते, अर्थात् कथयित्वा। शक्रः इत्यत्र शक्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् इन्द्रः। तत्रैव इति अव्ययपदम् अस्ति। अत्र तत्र एव इति सन्धिविच्छेदः अस्ति, अर्थात् तस्मिन् समये एव। अन्तर्हितः इत्यत्र अन्तर्हित इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् अन्तर्धानः अथवा लुप्तः। अभवत् इत्यत्र भूधातुः लङ्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् जातः। मित्राणि, अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। अन्तर्हितः अभवत् अर्थात् गुप्तः अभवत्। कः अन्तर्हितः अभवत्? शक्रः अन्तर्हितः अभवत्। शक्रः कुतः अन्तर्हितः अभवत्? शक्रः तस्मात् स्थानात् अन्तर्हितः अभवत्। शक्रः किं कृत्वा अन्तर्हितः अभवत्? शक्रः उक्त्वा अन्तर्हितः अभवत्। मित्राणि, अधुना अन्तिमं श्लोकं पश्यामः। अतः सत्यमेव उक्तम्। धनस्य निस्सारलघोः ससारो यद्दीयते लोकहितोन्मुखेन निधानतां याति हि दीयमानम् अदीयमानं निधनैकनिष्ठम्। अधुना अस्य श्लोकस्य पदच्छेदं पश्यामः। धनस्य निस्सारलघोः सः सारः यद् दीयते लोकहितः उन्मुखेन निधानतां याति हि दीयमानम् अदीयमानं निधनैकनिष्ठम्। अधुना अस्य श्लोकस्य अन्वयं पश्यामः। निस्सारलघोः धनस्य सः सारः यत् लोकहित उन्मुखेन दीयते दीयमानं धनं निधनतां हि याति अदीयमानं धनं निधनैकनिष्ठं भवति। अधुना अस्य भावार्थं पश्यामः।
धनं सारहीनं भवति। यदि अस्य धनस्य उपयोगः लोककल्याणाय दानं दत्त्वा भवति तदा एतत् सम्पन्नतां समृद्धिं च गच्छति। यस्य धनस्य उपयोगः दानरूपेण न भवति तद्धनं विनाशं प्रति गच्छति, अर्थात् नूनं विनष्टं भवति। मित्राणि, अधुना अस्य श्लोकस्य आङ्ग्लार्थं पश्यामः। Money is unstable by nature. If it is spent in the welfare of the people, then it is worthy and reaches great places. But it perishes if kept locked and unspent. अधुना अस्य श्लोकस्य शब्दार्थान् पश्यामः। अतः इति अव्ययपदम् एवं प्रकारेण इत्यर्थं बोधयति। सत्यम् इत्यत्र सत्य इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् नृतम्। एव इति अव्ययपदं वर्तते, अर्थात् निश्चितम्। उक्तम् इत्यत्र वच् धातुः क्त प्रत्ययः नपुंसकलिङ्गप्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कथितम्। धनस्य इत्यत्र धन इति अकारान्तनपुंसकलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् वित्तस्य। निस्सारलघोः इत्यत्र निस्सारलघु इति उकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् सारहीनस्य अधमस्य। सः इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् असौ। सारः इत्यत्र सार इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् महत्त्वम्। यत् इत्यत्र यद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति। दीयते इत्यत्र दाधातुः कर्मणि लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् दानं क्रियते। लोकहितोन्मुखेन इत्यत्र लोकहितोन्मुख इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् विश्वकल्याणं कर्तुम्। दीयमानम् इत्यत्र दाधातुः शानच् प्रत्ययः विशेषणपदं नपुंसकलिङ्गप्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् ददत्। निधानताम् इत्यत्र निधानता इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् सम्पन्नताम्। हि इति अव्ययपदं वर्तते, अर्थात् निश्चयेन। याति इत्यत्र याधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् प्राप्नोति। अदीयमानम् इत्यत्र दाधातुः शानच् प्रत्ययः विशेषणपदं नपुंसकलिङ्गप्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् न ददत्। निधनैकनिष्ठम् इत्यत्र निधनैकनिष्ठ इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् सुनिश्चितनाशम्। याति इत्यत्र याधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् प्राप्नोति। मित्राणि, अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। दीयते अर्थात् दानं क्रियते। किं दीयते? सः सार्थकः अंशः दीयते। कस्य सः सार्थकः अंशः दीयते? धनस्य सः सार्थकः अंशः दीयते। कीदृशस्य धनस्य सः सार्थकः अंशः दीयते? निस्सारलघोः धनस्य सः सार्थकः अंशः दीयते।
निस्सारलघोः धनस्य सः सार्थकः अंशः केन दीयते? निस्सारलघोः धनस्य सः सार्थकः अंशः लोकहित उन्मुखेन दीयते। दीयमानं धनं कां याति? दीयमानं धनं निधानतां याति। अदीयमानं धनं कीदृशं भवति? अदीयमानं धनं निधनैकनिष्ठं भवति। मित्राणि, एतावता अस्माभिः चतुर्थः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।